विधिं कृषयन्ति। ओके, चलिए एतत् किम् अस्ति? एतत् किम् अस्ति? यस गणित। एतत् आम्रम् अस्ति। एतत् किं वर्णः अस्ति? एतत् पीतः वर्णः अस्ति। ओके, यस, सिट डाउन, वेरी गुड। नेक्स्ट इज एतत् किम्? एतत् तृणपत्रम् अस्ति। एतत् तृणपत्रम् अस्ति। एतत् किं वर्णः अस्ति? एतत् रक्तवर्णः अस्ति। एतत् रक्तः वर्णः अस्ति। यस, सिट डाउन। ओके, नेक्स्ट एतत् किम् अस्ति? यस, आप। एतत् सेबम् अस्ति। एतत् सेबम् अस्ति। ओके, एतत् किं वर्णः अस्ति? एतत् रक्तः वर्णः अस्ति। एतत् रक्तः वर्णः अस्ति। यस, वेरी गुड, सिट डाउन। नेक्स्ट इज एतत् किम् अस्ति? यस, परी। एतत् नारङ्गम् अस्ति। एतत् नारङ्गम् अस्ति। ओके, एतत् किं वर्णः अस्ति? एतत् नारङ्गम् वर्णः अस्ति। एतत् नारङ्गम् वर्णः अस्ति। ओके, सिट डाउन। नेक्स्ट इज एतत् किम् अस्ति? यस, आप। एतत् कदलीफलम् अस्ति। एतत् कदलीफलम् अस्ति। एतत् किं वर्णः अस्ति? एतत् पीतः वर्णः अस्ति। यस, एतः पीतः वर्णः अस्ति। किं वर्णः? एतः पीतः वर्णः अस्ति। पीतः वर्णः अस्ति। यस, ओके, वेरी गुड, सिट डाउन। नेक्स्ट इज एतत् किम् अस्ति? यस, एतत् द्राक्षाफलम् अस्ति। एतत् द्राक्षाफलम् अस्ति। एतत् किं वर्णः अस्ति? एतत् हरितवर्णः अस्ति। एतत् हरितवर्णः अस्ति। किं वर्णः अस्ति? यस, एतत् तारबूजम् अस्ति। एतत् तारबूजम् अस्ति। एतत् किं वर्णः अस्ति? एतत् हरितवर्णः अस्ति। एतत् हरितवर्णः अस्ति। एतत् किं वर्णः अस्ति? एतत् हरितवर्णः अस्ति। एतत् हरितवर्णः अस्ति। यस, सिट डाउन। ओके बेटा, यस, एक बार